अथ इदानीं शाब्दबोध सहकारकारणानि उच्यन्ते। अथ शाब्दबोध सहकारिकारणानि आकांक्षा योग्यता आसक्ति तात्पर्याणि। सहकारी कारणं सहकारिकारणशब्दस्य अयमर्थः मुख्यकारणजन्यं कार्यं तद्जनकत्वे सति मुख्यकारणभिन्नत्वं सहकारिकारणत्वम् इति। मुख्यकारणेन कार्यं जायते, मुख्यकारणजन्यं भवति कार्यं। तादृशकार्ये जननीये अन्यदपि किञ्चित् कारणं भवति, परन्तु तस्य मुख्यकारणत्वं नास्ति। तथा च मुख्यकारणजन्य कार्यजनकत्वे सति मुख्यकारणभिन्नत्वं सहकारिकारणत्वम् इति सहकारिकारणस्य लक्षणं। तत्र आकांक्षा योग्यता आसक्तिः तात्पर्यम् इति सहकारिकारणचतुष्टयं वर्तते। तत्र प्रथमं तावत् आकांक्षा उच्यते। सा च वाक्यसमयग्राहिक आकांक्षा। वाक्यसमयग्राहिका आकांक्षा वाक्यसमयः वाक्यसङ्केतः गामानय इति केनचित् उक्तौ अस्माकं तत्र अर्थबोधः जायते। तत्र सङ्केतः वर्तते, समयः वर्तते, बोधः तस्मात् जायते। बोधजनने कारणम् आकांक्षा इत्युच्यते। सा च एकपदार्थज्ञाने तदर्थ अन्वययोग्य अर्थस्य यद् ज्ञानं तद्विषय इच्छा अस्य अन्वयर्थः कः इत्येवं रूपा पुरुषनिष्ठैव, तथापि तस्याः तद्विषये अर्थे आरोपः। सा च आकांक्षा च एकपदार्थज्ञाने। कुत्र एकपदार्थज्ञानम् इति चेत् गामानय इति उक्तं। तत्र गामानय इति सम्पूर्णवाक्ये उक्ते सति तत्र एकपदार्थज्ञानं नास्ति, वाक्यार्थज्ञानमेव वर्तते। ततः अत्र एकपदार्थज्ञाने इत्युक्तौ एकपदार्थमात्रज्ञाने इत्यर्थः, एकपदार्थमात्रज्ञाने इत्यर्थः। तथा च गाम् इत्युक्तं। गाम् इत्युक्तौ गोकर्मक इत्यर्थस्य प्रतीतिः वर्तते, इत्यर्थस्य बोधः जायते। एवम् एकपदार्थज्ञाने जाते, एकपदार्थबोधे जाते तदर्थान्वयी अर्थस्य। तदर्थान्वयी यः अर्थः बुद्धः तदर्थे अन्वयिनः अपरस्य अर्थस्य। गामिति एकपदस्य अर्थमिदानीं जातं। गोकर्मक इत्यर्थस्य अर्थः बुद्धः। तादृशपदार्थे अन्वयी अन्यः पदार्थः कः इति जिज्ञासा जायते, इति ज्ञानम् इति जिज्ञासा जायते। तत्र आनय इत्यपि उक्तौ तत्र जिज्ञासा नास्ति, तदेव उच्यते। आनय इति पदार्थज्ञानात् पूर्वं केवलं गोकर्मः इति मात्र ज्ञाने गोकर्मः इति पदार्थे अन्वयिनः अन्यस्य पदार्थस्य जिज्ञासा जायते। अन्यपदार्थः कः इति जिज्ञासा जायते। यद् ज्ञानं तद्विषयक इच्छा। अन्यस्य पदार्थस्य यद् ज्ञानम्, आनय इत्यादि पदार्थस्य यद् ज्ञानं, बधान गामानय गां बधान इत्यादि पदार्थस्य ज्ञानम्। अन्यदपि वक्तुं शक्यते, केवलं देवदत्तः इति उच्यते। किं करोति इति आकांक्षा। गच्छति इति प्रयुक्तो आकांक्षा नास्ति,
गच्छतीति प्रयोगात् पूर्वं तत्र आकाङ्क्षा जायते। तत्र तादृश तद् ज्ञातुम् अन्यपदार्थः कः इति ज्ञानम् आवश्यकं। तद्विषयक इच्छा तद् ज्ञानविषयक इच्छा जायते। अन्यपदार्थः कः इति ज्ञानविषयकः इच्छा जायते। तथा च तदानीम् अयं संशयः, इच्छा नाम आत्मगुणः, इच्छा च चेतनवस्तुषु पुरुषेषु एव जायते। अतः अस्य अन्वयर्थः कः इति ज्ञानं पुरुषस्य इत्युक्तौ मनुष्यस्य, पुरुषस्य एव शास्त्रज्ञानं न तु स्त्रीणाम्। अतः पुरुषस्य इत्युच्यते। अस्तु तावत् तत्र पुरुषस्य एव जायते, मनुष्यस्य एव चैतन्यवतः एव जायते। तदा अत्र तु उक्तं पदार्थस्य इति। तत् कथम् इति चेत् पदार्थे आरोप्यते इति। पुरुषनिष्ठा इच्छा पदार्थे आरोप्यते। पुरुषे इच्छा वर्तते, सा इच्छा पदार्थे आरोप्यते। तत्र तस्य स्वरूपमुच्यते। अस्य अन्वयर्थः कः, आकाङ्क्षः स्वरूपमुच्यते। अस्य अन्वयर्थः कः इति। गाम् इत्युक्तं, गाम् इत्यस्य अर्थो बुद्धः। गाम् इत्यत्र अन्वयी अपरपदार्थः आवश्यकः। सः अपरपदार्थः कः। गच्छति इत्युच्यते, कः इति आकाङ्क्षा जायते। तदा गच्छति इत्यत्र अन्वययोग्यः अन्यः पदार्थः कः इति आकाङ्क्षा जायते। देवदत्तमात्रोक्तौ तत्र अन्वयक्रिया का इति आकाङ्क्षा जायते। इति पदार्थे आकाङ्क्षा आरोप्यते। पुरुषनिष्ठैव तथापि तस्याः स्वविषये अर्थे आरोप्यते, आरोपः क्रियते। अयमर्थः अर्थान्तरम् आकाङ्क्षतीति व्यवहारात्। अयमर्थः गोकर्मक रूपः अर्थः अर्थान्तरम् आकाङ्क्षते। केवलं गोकर्मक इत्युक्तौ तत्र अर्थज्ञानं न समग्रम्। अतः अर्थान्तरम् अन्यत् अर्थमपि आकाङ्क्षते इति स्वभावतः अस्माकं बोधः जायते। अतः अयम् अर्थः एकपदार्थः अपरपदार्थम् आकाङ्क्षते। गामित्युक्तौ तत्र अन्वयर्थः आनया इति वा बधाना इति वा तस्य जिज्ञासा जायते। देवदत्तः इत्युक्तौ किं करोति, पचति वा, गच्छति वा, पठति वा इत्यादि पदार्थान्तरम् आकाङ्क्षते इति। अयमर्थो अर्थान्तरम् आकाङ्क्षति इति व्यवहारात्। इदमेव अभिधानापर्यवसानम् इत्युच्यते। एतादृश आकाङ्क्षा एव अभिधापर्यवसानम्। अभिधा अर्थोपस्थितिः, अभिधा नाम अर्थोपस्थितिः। तस्याः अभिधायाः उपस्थितेः अपर्यवसानम्, अर्थ अपर्यवसानम्, अपर्यवसानम् अपरिसमाप्तिः, न पर्यवसानम् अपर्यवसानम्, अपरिसमाप्तिः। अर्थः समाप्तो न भवति इति। अभिधा नाम अर्थोपस्थितिः, अभिधायाः अर्थोपस्थितेः अपर्यवसानम् अपरिसमाप्तिः। अर्थोपस्थितिः न समाप्ता, अर्थस्य पूर्णतया बोधो न जायते इति। अर्थस्य अपरिसमाप्तिः, अर्थोपस्थितेः अर्थबोधस्य अपरिसमाप्तिः, अपूर्णता तत्र वर्तते। पूर्णता नास्ति, अर्थोपस्थितेः पूर्णता नास्ति इत्युच्यते। तथा च आकाङ्क्षायाः नामान्तरम् उक्तं किम्, अभिधान अपर्यवसानम् इति। अभिधान अपर्यवसानम् आकाङ्क्षैव किमुच्यते, अभिधान पर्यवसानम् इत्युच्यते। अत्र अयं संशयः, पुरुषनिष्ठायाः इच्छायाः पदार्थे आरोपः इत्युक्तम्। पुरुषनिष्ठायाः पदम् अस्माभिः प्रयुज्यते। अतः
അർത്ഥനിഷ്ഠ പുരുഷനിഷ്ഠായാः ഇച്ഛായാः പദേ ഏവ ആരോപः അസ്തു. കിമർത്ഥം അർത്ഥേ ആരോപः ഇതി. പുരുഷനിഷ്ഠा ഭവതി ഇച്ഛ. अस्माभिः पदमेव प्रयुज्यते न तु पदार्थः प्रयुज्यते. अतः पुरुषनिष्ठायाः इच्छायाः पदे एव आरोपः अस्तु. किमर्थं पदार्थे आरोपः इति चेत् पदे एवम् आरोपं कर्तुं न शक्यते. पुरुषनिष्ठायाः इच्छायाः अर्थे एव आरोपः युज्यते. पदे तु आरोपः न युज्यते. कुतः? पदे तु न आरोपः अर्थबोध उत्तरमेव आकाङ्क्ष उदयात्. अर्थबोध उत्तरमेव आकाङ्क्ष उदयात्. प्रथमं पदं प्रयुज्यते. पदप्रयोगात् च अर्थज्ञानं भवति. अर्थे ज्ञाते तदनन्तरमेव अत्र अन्वयर्थः कः इति जिज्ञासा जायते, आकाङ्क्षा जायते. अतः इच्छायाः अर्थे एव आरोपः, पदे तु न आरोपः इति. पदज्ञान अनन्तरमेव गामिति केनचित् प्रयुक्तः तस्य पदस्य अर्थज्ञानं जातं. पदस्य उच्चारणात् अर्थज्ञानं जातम्. अर्थज्ञान अनन्तरमेव जिज्ञासा जायते, ज्ञानेच्छा जायते. तादृश इच्छायाः अत एव अर्थ एव आरोपः कर्तुं शक्यते, न तु पदे एव. इदमेव कारणं. पद उच्चारण अनन्तरमेव आकाङ्क्षा जायते. आकाङ्क्षायाः पूर्वं विद्यमाने पदे किम् आरोप्य कस्य आरोपः न युक्तः? जिज्ञासाया आरोपः न युक्तः इति. पदे तु न आरोपः अर्थबोधोत्तरमेव आकाङ्क्ष उदयात्. पदं साकाङ्क्षम् इति तु साकाङ्क्षार्थबोधकम् इत्यर्थकं. ननु पदं साकाङ्क्षम् इति प्रयोगः वर्तते. देवदत्तः इत्युच्यते. तदानीम् अस्माभिरुच्यते केवलं देवदत्तः इति भवता उच्यते. देवदत्तपदमत्र साकाङ्क्षम्. अत्र अर्थः न पूर्णः. अतः देवदत्तपदं साकाङ्क्षम् इति. तद्वत् पचति इत्युक्तौ केवलं पचति इत्युक्तौ अस्माकम् अर्थज्ञानं नास्ति. कः पचति, किं पचति इत्यादि अर्थज्ञानम् आवश्यकम्. अतः पचति इति पदं साकाङ्क्षम् इति अस्माभिः स्वभावतः किमुच्यते? पदं साकाङ्क्षम् इत्युच्यते. इदानीं तु अस्माभिरुक्तम् अर्थे एव आरोपः इति. ज्ञानस्य अर्थे एव आरोपः इत्युक्तं. पदं साकाङ्क्षम् इत्यपि अस्माभिः उच्यते. तत् कथम् इति चेत् पदं साकाङ्क्षम् इत्यस्य आकाङ्क्षार्थबोधकम्. इदं पदम् आकाङ्क्षार्थबोधकम् इत्येव अर्थः. इदं पदं देवदत्तः इति पदं. तत्र आकाङ्क्षा वर्तते. तस्य अर्थः बुद्धः. तस्य अर्थस्य किं वर्तते? अपरार्थज्ञाने आकाङ्क्षा वर्तते. तादृश अर्थज्ञाने बोधकं पदम् इत्येव अर्थः. न तु पदे आकाङ्क्षा. पदे उच्चारिते अर्थज्ञानं जातम्. अर्थज्ञानादनन्तरम् अस्मिन्नर्थे अन्वयर्थः कः इति आकाङ्क्षा जायते. तादृश आकाङ्क्ष उत्थापकं पदम् इत्येव कस्य अर्थः? पदं साकाङ्क्षम् इत्यस्य अर्थः इति. तदुक्तं समर्थसूत्रे भाष्ये. परस्परव्यपेक्षां सामर्थ्यम् एके. का पुनः शब्दयोः व्यपेक्षा? न ब्रूमः शब्दयोरिति. किं तर्हि अर्थयोः इति. तत्र समर्थसूत्रं भाष्यं प्रमाणत्वेन उच्यते. कुत्र? अर्थस्यैव आकाङ्क्षा. अपरपदार्थ आकाङ्क्षा अर्थस्यैव, न तु पदस्य इत्यत्र तपरसूत्रं प्रमाणत्वेन उच्यते. न तपरसूत्रं, समर्थसूत्रं प्रमाणत्वेन उच्यते. समर्थसूत्रं समर्थपदविधिः इति सूत्रं. समासादीनाम् आरम्भे एव समर्थपदविधिः इत्युच्यते. तत्र सामर्थ्यं किम् इति आकाङ्क्षायाम् एकार्थीभावः सामर्थ्यम् इति सिद्धान्तः. वैयाकरणमते एकार्थीभावः
सामर्थ्यं। नैयायिकस्तु एकार्थीभावः सामर्थ्यमिति न अङ्गीकुर्वन्ति। व्यपेक्षा तेषां मते सामर्थ्यम्। अतः एवम् अभिप्रायभेदः वर्तते इत्यतः भाष्यकारेण प्रथममेव समर्थशब्दस्य अर्थः कः, समर्थशब्दस्य एकार्थीभावो वा अर्थः, व्यपेक्षा वा अर्थः इति संशयः प्रथमं चोदितः। तत्र उक्तं व्यपेक्षा अस्तु, सामर्थ्यं व्यपेक्षा अस्तु इति प्रथमपक्षः आरब्धः। तत्र च यदि व्यपेक्षा सामर्थ्यं तर्हि पदयोः का व्यपेक्षा इति पूर्वपक्षिणा चोद्यं कृतं। पदानां का व्यपेक्षा, पदानां व्यपेक्षा नास्ति, व्यपेक्षा अर्थानामेव वर्तते इति मनसि कृत्वा पूर्वपक्षिणा चोदितं पदानां का व्यपेक्षा इति। व्यपेक्षा अत्र उक्तरीत्या अन्योन्य आकाङ्क्षा एव व्यपेक्षा, तत्र शब्दानां का व्यपेक्षा इति पूर्वपक्षिणा चोदितं। तदानीं च सिद्धान्तेन उक्तं न ब्रूमः पदानामिति अपि तु अर्थानाम् इति। तदेव अत्र प्रमाणं भवति, अर्थानामेव व्यपेक्षा। तत्र उदाहरणमपि उक्तं भाष्यकारेण, राज्ञः पुरुषः इत्युच्यते। राज्ञः पुरुषः इत्युक्तौ राजा विचारयति अयं पुरुषः मम इति, राजानम् आकाङ्क्ष पुरुषम् आकाङ्क्षति, पुरुषः राजानम् आकाङ्क्षति, अहम् अस्य इति। अस्माभिः किम् उच्यते, राज्ञः पुरुषः इत्युच्यते। तत्र राज्ञः कीदृश आकाङ्क्षा, अयं पुरुषः मम इति आकाङ्क्षा। पुरुषस्यापि आकाङ्क्षा वर्तते अहम् अस्य राज्ञः इति। एवञ्च राज्ञः इति पदं राजपदार्थः पुरुषपदार्थम् आकाङ्क्षति, पुरुषपदार्थः राजपुरुषम् आकाङ्क्षति इति पदार्थयोरेव परस्पर आकाङ्क्षा, न तु शब्दयोः इति समर्थसूत्रे भाष्ये उक्तं। तादृशभाष्यमेव प्रमाणं भवति इच्छायाः, पुरुषगतायाः इच्छायाः पदे आरोपः नास्ति, किन्तु अर्थे एव आरोपः इत्यत्र। ईदृश जिज्ञास उत्थापकं च एकपदार्थे अपरपदार्थव्यतिरेकप्रयुक्तस्य अन्वयबोधाजनकत्वस्य ज्ञानम् इति तद्विषये तादृश अन्वयबोधाजनकत्वे अपि आकाङ्क्षति व्यवहारः। तादृशबोध अजनकत्वेपि आकाङ्क्षति व्यवहारः। कीदृशबोधाजनकत्वे, ईदृश जिज्ञासा विषये, कीदृश जिज्ञासा विषये अयं पदार्थः पदार्थान्तरम् आकाङ्क्षति, अस्य अन्वयर्थः कः इत्यादि आकाङ्क्षा उत्थापकम्, आकाङ्क्षाम् उत्थापयति कश्चित् पदार्थः। अतः आकाङ्क्षा उत्थापकं च एकपदार्थे अपरपदार्थव्यतिरेकप्रयुक्तः। एकपदार्थे एकमात्रपदार्थे एकपदार्थमात्रे अपरपदार्थव्यतिरेकप्रयुक्तः, अपरपदार्थज्ञानव्यतिरेकप्रयुक्तः। अपरपदार्थव्यतिरेकप्रयुक्तः इत्यस्य अपरपदार्थज्ञानव्यतिरेकप्रयुक्तस्य, अपरपदार्थज्ञान अभावप्रयुक्तस्य, अपरपदार्थज्ञान अभावप्रयुक्तस्य उत्थापकत्वं वर्तते। केवलं गाम् इत्युक्तौ तत्र गाम् इति पदज्ञानस्य आकाङ्क्षोत्थापकत्वं वर्तते। कीदृश आकाङ्क्षोत्थापकत्वम्, अत्र गाम् इत्यत्र अन्वयर्थः अपरपदार्थः कः इति आकाङ्क्षा। तादृश आकाङ्क्षायाः उत्थापकत्वं कुत्र वर्तते, गाम् इत्यादिपदे वर्तते।
आकांक्षा उत्थापकत्वं कीदृशाकांक्षा अस्य अन्वयर्थः कः इत्यादिरूप आकांक्षा आकांक्षा कुतः जायते एकपदार्थमात्रज्ञाने अपरपदार्थज्ञानस्य अभावप्रयुक्तः आकांक्षा एकपदार्थमात्रज्ञाने अपरपदार्थस्य ज्ञान अभावात् आनया इत्यादि पदार्थज्ञान अभावात् अभावप्रयुक्तः अभावादेव किं जायते आकांक्षा जायते तथा च एकपदार्थज्ञानस्य किं वर्तते आकांक्षोत्थापकत्वं वर्तते एकपदार्थज्ञाने आकांक्षा जायते इत्यतः तादृशस्य एकपदार्थज्ञानस्य आकांक्षा उत्थापकत्वं वर्तते अन्वयबोध अजनकत्वं न समाप्तम् एकपदार्थे अपरपदार्थव्यतिरेकप्रयुक्तः एकपदार्थे अपरपदार्थव्यतिरेकज्ञानप्रयुक्तः बोधाजनकत्वं बोधो न जायते बोधाजनकत्वं तत्र वर्तते एकपदार्थमात्रज्ञाने अपरपदार्थज्ञान अभावात् तत्र एकपदार्थज्ञाने एकपदार्थमात्रज्ञाने अपरपदार्थज्ञान अभावात् बोधः न सम्पूर्णः बोधाजनकत्वं तत्र वर्तते गामिति मात्रोक्तौ तत्र बोधाजनकत्वं वर्तते गाम् आनय इत्युक्तौ तु बोधः जायते इति तत्र बोधाजनकत्वं तस्य ज्ञानं कस्य ज्ञानं बोधाजनकत्वस्य ज्ञानम् अन्यपदार्थस्य ज्ञान अभावात् अत्र बोधाजनकत्वं वर्तते तादृश बोधाजनकत्वस्य ज्ञानमपि अत्र बोधः न पूर्णः मम बोधो न जातः अस्य अर्थः कः इति बोधः न जातः इति तादृशबोध अजनकत्वमपि बोध अजनकत्वस्य ज्ञानमपि तद्विषये पदार्थ बोध विषये तादृश अन्वयबोध अजनकत्वेपि आकांक्षा इति व्यवहारः तादृशबोध अजनकत्वं तादृशबोध अजनकत्वेपि अजनकत्वस्यापि केन पदेन व्यवहारः आकांक्षा इति पदेन व्यवहारः एवञ्च एकपदार्थमात्रज्ञाने अपरपदार्थस्य ज्ञान अभावात् तत्र तत्र अन्वयर्थः कः इति आकांक्षा जायते तत्र आकांक्षाज्ञानम् आकांक्षा उत्थापकत्वं कस्य वर्तते एकपदार्थज्ञानस्य वर्तते तादृश एकपदार्थज्ञानं यस्य एकपदार्थज्ञानस्य आकांक्षोत्थापकत्वं वर्तते अत्र अन्वयर्थः कः इति आकांक्षोत्थापकत्वं वर्तते तादृश आकांक्षोत्थापकत्वं यस्य ज्ञानस्य वर्तते तादृशज्ञानस्यापि केन शब्देन व्यवहारः आकांक्षाशब्देन व्यवहारः इति आकांक्षा इति व्यवहारः अत्र इदानीं पुरुषे विद्यमानायाः जिज्ञासायाः पदार्थे समवायसम्बन्धेन आरोपं कृत्वा आकांक्षायाः लक्षणम् उक्तं पुरुषे विद्यमानस्य आकांक्षायाः अथवा पुरुषे विद्यमानस्य जिज्ञासायाः समवायसम्बन्धेन पदार्थे आरोपं कृत्वा लक्षणम् उक्तं तत्र आरोपार्थे गौरवं वर्तते इत्यतः लक्षणान्तरम् उच्यते यद्वा उत्थापकता विषयद अन्यतरसम्बन्धेन उभयसम्बन्धेन वा अर्थान्तरजिज्ञासा आकांक्षा इति अर्थान्तरजिज्ञासा आकांक्षा कीदृश अर्थान्तरजिज्ञासा केन सम्बन्धेन अर्थान्तरजिज्ञासा उत्थापकता विषयदा अन्यतरसम्बन्धेन उत्थापकता सम्बन्धेन वा विषयदा सम्बन्धेन वा अतः अन्यतरसम्बन्धेन उत्थापकता सम्बन्धेन अर्थान्तरजिज्ञासा
उत्थापकतासम्बन्धेन अर्थान्तरजिज्ञासा तद्वत् विषयतासम्बन्धेन अर्थान्तरजिज्ञासा आकाङ्क्षा अथवा तदुभयसम्बन्धेन एकस्मिन्नेव लक्ष्ये किं वर्तते उत्थापकता वर्तते विषयता च वर्तते तादृश उत्थापकता विषयता उभयसम्बन्धेन पदार्थान्तर जिज्ञासा आकाङ्क्षा इति। अत्र को भेदः पूर्वत्र समवायसम्बन्धः अत्र तु सम्बन्धस्य भेदः वर्तते उत्थापकता सम्बन्धः अथवा विषयता सम्बन्धः प्रत्येकं सम्बन्धः अथवा उत्थापकता विषयता उभयसम्बन्धः इति सम्बन्धे भेदः आकाङ्क्षा अपरपद आकाङ्क्षा सर्वत्रापि वर्तते। तत्र आद्यं प्रथमस्य उदाहरणम् उत्थापकता विषयता अन्यतरसम्बन्धेन यदि यदुक्तं तत्र उदाहरणं पश्यमृगो धावति इति। अत्र दर्शनार्थस्य कारकधावनाकाङ्क्ष उत्थापकत्वं धावनं तु तद्विषयः इति। पश्यमृगो धावति इत्युच्यते एकेन अपरं प्रति उच्यते पश्य इति। पश्य इत्युक्तौ किं मया द्रष्टव्यम् इति संशयः इतरस्य जायते पश्य इत्युक्तौ। अतः पश्य इति पदम् आकाङ्क्षाम् उत्थापयति किं मया द्रष्टव्यम् इत्येवं रीत्या आकाङ्क्षाम् उत्थापयति। तदानीम् उच्यते मृगो धावति इति। अत्र पश्यमृगो धावति इत्यस्य विस्तरेण अर्थः पश्चात् धातुप्रकरणे भविष्यति। इदानीम् अत्र यद् आवश्यकं तदेव उच्यते। धावति इत्यनेन धावनं विवक्षितं मृगकर्तृक धावनं विवक्षितं तथा च पश्य मृगो धावति इत्युक्तौ मृगकर्तृकं धावनं पश्य इति तथा इत्यर्थः भवति। तथा च पश्य इत्युक्तौ किं मया द्रष्टव्यम् इति तत्र पश्य इति पश्यपदार्थः आकाङ्क्षाम् उत्थापयति। कीदृश आकाङ्क्षाम् उत्थापयति धावनरूपस्य पदार्थस्य जिज्ञासाम् उत्थापयति। धावनक्रिया च दर्शनं च धावनक्रिया विषयकः दर्शनं च धावनक्रिया विषयकः तथा च पश्यमृगो धावति इत्यत्र दर्शनं विषयतासम्बन्धेन पश्य इत्येतत् उत्थापकतासम्बन्धेन च अपरपदार्थम् आकाङ्क्षति। पश्य किं द्रष्टव्यं धावति अतः किम् इति इत्येवं रूपेण धावति इत्येतत् विषयतासम्बन्धेन दर्शनक्रियाम् आकाङ्क्षति। पश्य इत्येतत् उत्थापकतासम्बन्धेन किं द्रष्टव्यम् इत्यादिरूपेण उत्थापकतासम्बन्धेन धावनक्रियाम् आकाङ्क्षते इति एकत्र उत्थापकतासम्बन्धेन अपरत्र तु विषयतासम्बन्धेन इति उत्थापकता विषयता अन्यतरसम्बन्धेन तत्र अन्यपदार्थस्य जिज्ञासा जायते। पश्येत्यत्र उत्थापकतासम्बन्धेन अन्यपदार्थस्य धावनरूपपदार्थस्य जिज्ञासा जायते। धावति इत्यस्य विषयतासम्बन्धेन धावति अतः किं वर्तते इति विषयतासम्बन्धेन तस्य जिज्ञासा जायते। पश्य इत्यस्य जिज्ञासा जायते पश्यपदार्थस्य जिज्ञासा जायते इति। अत्र दर्शनार्थस्य कारकधावन आकाङ्क्ष उत्थापकत्वं कारकभूतस्य कर्मभूतस्य धावनस्य आकाङ्क्षा उत्थापकत्वं धावनं तु तद्विषयः तद्विषयः दर्शनविषयः इति। अन्त्यं तु पचति तण्डुलं देवदत्तः इत्यादौ क्रियाकारकयोः द्वयोरपि परस्परं तदुत्थापकत्वात् तद्विषयत्वात् च। अन्त्यं द्वितीयं
ഉദ്ധാവകത വിഷയത ഉഭയസംബന്ധേന യദുക്തം തത് ദ്വിതീയം അന്തിമം തത് ദേവദത്തഃ ഓദനം പചതി ഇത്യാദൗ. ദേവദത്തഃ ഇത്യുച്യത്തെ. ദേവദത്തപദസ്യ അർത്ഥജ്ഞാനം ജാതം. തദാനീം കിം കരോതി ഇത്യാകാംക്ഷ ജായത്തെ. അർത്ഥാത് കാരകസ്യ സർവഥാ ക്രിയാം ഉത്ഥാപയതി. കാരകം സർവഥാപി ക്രിയാം ഉത്ഥാപയതി. കിം കരോതി ഇത്യാദി സംശയാത്. കാരകം ച ക്രിയാം ഉത്ഥാപയതി. ദേവദത്ത കാരകം പചതി. കഹ പചതി? കിം പചതി ഇതി കർത്തൃകാരകം കർമ്മകാരകം ച ആകാംക്ഷതി. അതഃ തത്ര ദേവദത്തഃ ഇതി കർത്തൃകാരകസ്യ ക്രിയാവിഷയക ഉത്ഥാപകത്വം വർത്തത്തെ. ക്രിയായാः പചതി ഇതി ക്രിയായാः കാരകവിഷയ ഉത്ഥാപകത്വം വർത്തത്തെ. एवञ्च उभयत्रापि उत्थापकत्वं वर्तते. अतः उभयत्रापि विषयत्वमपि वर्तते. पचति इत्यस्य पाकविषयः. देवदत्त इत्यत्र देवदत्तविषयः, देवदत्तकर्तृविषयः, पाकविषयकः इति विषयतासम्बन्धः उभयत्रापि वर्तते. तद्वत् उभयत्रापि किं वर्तते? उत्थापकतापि वर्तते. तदेव अत्र सूक्ष्म उक्तं. क्रियाकारकयोः द्वयोरपि क्रियाकारकयोः पचति इति क्रियायाः देवदत्तः तण्डुलम् इति कारकद्वयं तत्र वर्तते. तयोः च परस्परं तदुत्थापकत्वं क्रियायाः कारकोत्थापकत्वं कारकस्य क्रियोत्थापकत्वम् इति तदुत्थापकत्वम् इत्यस्य क्रियोत्थापकत्वं कारक उत्थापकत्वं च तद्विषयत्वं च वर्तते. क्रियाविषयत्वं कारकविषयत्वं च वर्तते. इति उभयोरपि क्रियायाः कारकस्य च उभयोरपि उत्थापकतासम्बन्धः वर्तते, विषयतासम्बन्धोऽपि वर्तते. इति उत्थापकता विषयता उभयसम्बन्धः तत्र वर्तते. एवं तदुत्थापकत्वमिति एवं तत्र अर्थान्तरजिज्ञासापि आकाङ्क्षा. उत्थापकतासम्बन्धेन अर्थान्तरजिज्ञासा, विषयतासम्बन्धेन अर्थान्तरजिज्ञासा, उत्थापकता विषयता उभयसम्बन्धेन अर्थान्तरजिज्ञासा. एतादृश अर्थान्तरजिज्ञासापि आकाङ्क्षा इत्युच्यते. अर्थान्तरजिज्ञासायाः अपि आकाङ्क्षाशब्देन व्यवहारः इति. अत एव खडकर्मत्वम् आनयनं कृतिः इत्यतो खडमानय इतिवत् न अन्वयबोधः. अत एव आकाङ्क्षायाः स्वीकारादेव आकाङ्क्षायाः शाब्दबोधे सहकारिकारणत्वात् एव. अत एव आकाङ्क्षा स्वीकारादेव आकाङ्क्षायाः शाब्दबोधं प्रति सहकारिकारणत्वात् एव गामानय इत्युक्तौ यादृशः शाब्दबोधः अस्माकं जायते तादृशः शाब्दबोधः खडकर्म आनयनं कृतिः इत्युक्तौ न जायते. खडः कर्म भवति. खडमानय इत्युक्तौ खडः कर्म भवति. आनय इत्यत्र आनयनं क्रिया च भवति. तथापि अर्थभेदः नास्ति. तथापि खडमानय इत्युक्तौ यः वाक्यार्थबोधः जायते तादृशवाक्यार्थबोधः खडकर्म आनयनं द्विति आनयनं कृतिः क्रिया इत्युक्तौ न भवति. कुतः? तत्र क्रिया नास्ति, कारकोऽपि नास्ति. खडमानय इत्यत्र खडमिति कर्मकारकम्, आनय इति क्रिया. खडकर्म आनयन कृति केवलं पदद्वयमेव वर्तते. तत्र कारकत्वं नास्ति, क्रियात्वमपि नास्ति. कारकार्थ क्रियार्थयोरेव परस्परम् आकाङ्क्षा जायते.
अतः खडम् आनय इत्युक्तौ खडम् इति कर्मकारकस्य आनय इति क्रियायाम् अन्वयः भवति. तत्र आकाङ्क्षा अस्ति. आनय इति क्रियायाः किमिति आकाङ्क्षा वर्तते. अतः खडमिति तत्र अन्वयति. अतः शाब्दबोधः जायते. अपरत्र तु खडकर्म आनयनं कृतिः इत्युक्तौ तु तत्र कारकं नास्ति, क्रिया अपि नास्ति. अतः तत्र आकाङ्क्षा नास्ति. आकाङ्क्षायाः अभावात् तत्र वाक्यार्थबोधोऽपि शाब्दबोधोऽपि न जायते इति. एवञ्च शाब्दबोधं प्रति आकाङ्क्षा कारणम् अस्त्येव इति. अत एव खडः कर्मत्वम् आनयनं कृतिरित्यतो खडमानय इति वद. खडमानय इत्युक्तौ यथा वाक्यार्थबोधः जायते तद्वत् इत्यर्थः. इति वद न बोधः. आकाङ्क्षा विरहात्. खडमानयेति विभक्त्यन्त आख्यातान्तयोरेव साकाङ्क्षत्वाच्च. विभक्त्यन्त आकाङ्क्षान्तयोरेव आकाङ्क्षा इति. एवम् आकाङ्क्षा उक्ता. आकाङ्क्षा वाक्यार्थज्ञाने शाब्दबोधे कारणं भवति, सहकारिकारणं भवति. आकाङ्क्षा स्वीकर्तव्या एव. यदि आकाङ्क्षा न स्वीक्रियते तर्हि खडमानय इत्यस्मात् यथा बोधो जायते तद्वत् खडकर्म आनयनं कृतिः इत्यस्मादपि बोधो जायेत इति. द्वितीयं सहकारिकारणं भवति योग्यता इति. योग्यता च परस्पर अन्वयप्रयोजकधर्मवत्वं. परस्पर अन्वयप्रयोजकधर्मवत्वं पदार्थद्वयं वर्तते. तयोः परस्परं यः अन्वयः तत्प्रयोजकः यः धर्मः तादृश धर्मवत्वं योग्यता इत्युच्यते. पदार्थद्वयं तस्मात् पदार्थद्वयं तयोः परस्परम् अन्वयः तादृश अन्वयप्रयोजकं प्रयोजकः धर्मः तादृशधर्मवत्वम् अत्र आवश्यकं. तदानीमेव योग्यता इत्युच्यते. तादृशधर्मवत्वं योग्यता. यत्र योग्यता वर्तते तादृश वाक्यं योग्यमित्युच्यते. योग्यं वाक्यं. यत्र तु योग्यता नास्ति तादृशं वाक्यम् अयोग्यम् इति च उच्यते. तत्र उदाहरणेन स्पष्टं भविष्यति. पयसा सिञ्चति इति वाक्यं योग्यम् अस्ति च. सेक अन्वयप्रयोजकद्रवद्रव्यत्वं योग्यता जले. करणत्वेन जलान्वयप्रयोजक आर्द्रीकरणत्वं योग्यता सेकक्रियाय. अत्र पदद्वयं पयसा सिञ्चति इति. पयसा जलेन इति पदार्थः, सिञ्चति सेकक्रिया इति पदार्थः. तत्र पयसा सिञ्चति इत्युक्तौ अस्माभिरालोच्यते सेकक्रिया नाम आर्द्रीकरणं. सेकक्रियया जलेन वस्तुनः आर्द्रीकरणं भवति. तथा च सेकक्रिया नाम आर्द्रीकरणम्. आर्द्रीकरणयोग्यता. सेकक्रियायाम् अन्वययोग्यता कस्य वर्तते? सेकक्रियायोग्यस्य पदार्थस्य एव वर्तते. सेकक्रियायोग्यपदार्थः कः? द्रवद्रव्यरूपः. एवं च सेकक्रियायाम् अन्वयः द्रवद्रव्यरूपपदार्थस्य एव भवति. द्रवद्रव्यरूपपदार्थेनैव आर्द्रीकरणं कर्तुं शक्यते. तथा च जलेन पयसा इति अत्र उच्यते. पयसा सिञ्चति, जलेन सिञ्चति इत्युक्तौ आर्द्रीकरणयोग्यता जले वर्तते, पयसि वर्तते. तद्वत् पयसा जलेन करणेन, पयस जल तत्र करणं, तेन पयसा करणेन आर्द्रीकरणं कर्तुं शक्यते. जलेन आर्द्रीकरणं कर्तुं शक्यते.
ആർദ്രീകരണസ്യ യുക്തഃ ദ്രവദ്രവ്യത്വം പയസി ജലേ വർത്തതേ ച. അതः ഉഭയത്രാപി അന്വയയോഗ്യത അസ്തി. അന്വയയോഗ്യത പരസ്പര അന്വയപ്രയോജക ധർമ്മവത്വം. പരസ്പര അന്വയപ്രയോജക ധർമ്മവത്വം ദ്രവദ്രവ്യത്വ ധർമ്മവത്വം ജലേ വർത്തതെ. ആർദ്രീകരണ ധർമ്മവത്വം സേകക്രിയായാം വർത്തതെ. ദ്രവദ്രവ്യത്വം ജലേ വർത്തതെ, ആർദ്രീകരണത്വം സേകക്രിയായാം വർത്തതെ. അതः തയോः മിഥഃ യോഗ്യത വർത്തതെ. അതः പയസാ സിഞ്ചതീതി വാക്യം യോഗ്യം ഭവതി. അസ്തി ച സേകാന്വയ പ്രയോജക ദ്രവദ്രവ്യത്വം. സേകാന്വയ പ്രയോജക ദ്രവദ്രവ്യത്വം യോഗ്യത കുത്ര വർത്തതെ? പയസി ജലേ വർത്തതെ. കരണത്വേന ജലം കരണം ഭവതി. കരണത്വേന ജലാന്വയ പ്രയോജകം. ജലാന്വയ പ്രയോജകം ജലസ്യ അന്വയ പ്രയോജകം ആർദ്രീകരണം കുത്ര വർത്തതെ? സേകക്രിയായാം വർത്തതെ. ഇതി യോഗ്യത. അതയേവ വന്യനാ സിഞ്ചതി ഇതി വാക്യം അയോഗ്യം. വന്നേഹ സേകക്രിയാന്വയ പ്രയോജക ദ്രവദ്രവ്യത്വ അഭാവാത്. അതയേവ ഏതാദൃശ യോഗ്യതായാः ശബ്ദബോധേ സ്വീകാരാദേവ. ശബ്ദബോധേ ഏതാദൃശ യോഗ്യതായാः സ്വീകാരാദേവ വന്യനാ സിഞ്ചതി ഇതി വാക്യസ്യ യോഗ്യതാ നാസ്തി. ഇതി വാക്യം അയോഗ്യം ഭവതി. കുതः വന്യനാ സിഞ്ചതി ഇതി വാക്യം അയോഗ്യം ഭവതി? സേകോ നാമ ആർദ്രീകരണം. സേകോ നാമ ആർദ്രീകരണം. ആർദ്രീകരണം ദ്രവദ്രവ്യേനൈവ കർത്തും ശക്യത്തെ. അഗ്നിഃ ന ദ്രവദ്രവ്യഃ. അതः അഗ്നിനാ സേകം കർത്തും ന ശക്യത്തെ. ദ്രവദ്രവ്യേണൈവ സേകം കർത്തും ശക്യത്തെ. ആർദ്രീകരണം ശക്യത്തെ. അഗ്നിഃ ന ദ്രവദ്രവ്യഃ. അതः അഗ്നിനാ സേകം കർത്തും ന ശക്യത്തെ ഇത്യതः അഗ്നിനാ സിഞ്ചതി ഇതി വാക്യം അയോഗ്യം ഇത്യുച്യത്തെ. അതയേവ ഇത്യസ്യ യോഗ്യതായാः സ്വീകാരാദേവ വന്യനാ സിഞ്ചതി ഇതി വാക്യം അയോഗ്യം. വന്നേഹ സേകാന്വയ പ്രയോജക ദ്രവദ്രവ്യത്വ അഭാവാത്. സേകാന്വയ പ്രയോജക ദ്രവദ്രവ്യത്വം കുത്ര നാസ്തി? വന്നൗ നാസ്തി ഇത്യതः വന്യനാ സിഞ്ചതി ഇതി വാക്യം അയുക്തം. ഏതാദൃശ സ്ഥലേഷു ന അന്വയബോധഃ കിന്തു പ്രത്യേകം പദാർത്ഥബോധമാത്രം ഇതി നൈയായികാः. ഇതാനും നൈയായികാനാം വൈയാകരണാനാം ച തത്ര മതഭേദः വർത്തते. തദുച്യത്തെ ഏതാദൃശവാക്യേ. ഏതാദൃശവാക്യേ അയുക്തവാക്യേ യോഗ്യതാവിഹീനെ വാക്യേ അഗ്നിനാ സിഞ്ചതി ഇത്യാദി വാക്യേ കേവലം പദാർത്ഥജ്ഞാനമേവ ഭവതി. അഗ്നിനാ ഇത്യുച്യത്തെ. അഗ്നി കരണിക ഇത്യർത്ഥഃ ജ്ഞായത്തെ. സിഞ്ചതി ഇത്യുച്യത്തെ. സേകക്രിയ കരോതി ഇത്യർത്ഥോപി ജ്ഞായത്തെ. കിന്തു തത്ര കിം നാസ്തി? ശബ്ദബോധഃ നാസ്തി. പദാർത്ഥബോധ ഏവ ഭവതി. തത്ര അന്വയഃ നാസ്തി. അന്വയബോധः ശബ്ദബോധः. ശബ്ദബോധः തത്ര നാസ്തി. കുതः ശബ്ദബോധः നാസ്തി? അയുക്തത്വാത് യോഗ്യതായാः അഭാവാത്. एवञ्च नैयायिकैः उच्यते यत्र योग्यता नास्ति यत्र योग्यता अस्ति तत्रैव शाब्दबोधः. यत्र तु योग्यता नास्ति तत्र शाब्दबोधो न स्यात् इति तेषाम् अभिप्रायः. अतः उच्यते वह्निना सिञ्चति इत्यत्र वाक्यम् अयुक्तं भवति. वह्निना सेकं कर्तुं न शक्यते. वह्नेनः द्रवद्रव्यत्वं वह्नेः द्रवद्रव्यत्वं नास्ति. अतः तत्र शाब्दबोधः न स्यात्. शब्दबोधः न स्यात् इति नैयायिकानाम् अभिप्रायः. केवलं पदार्थबोधः एव भवति. अस्माभिः तु उच्यते वैयाकरणैः उच्यते तत्र शाब्दबोधः जायते एव इति. वह्निना सिञ्चति शाब्दबोधः जायते. वह्निना सेकं न क्रियते. येन केनापि मनुष्येण वह्निना सेकं न क्रियते. तथापि तत्र किं जायते? शाब्दबोधः जायते एव.
ഏതാദൃശസ്ഥലേഷു ന അന്വയബോധः കിന്തു പ്രത്യേകം പദാർത്ഥബോധമാത്രം ഇതി നൈയായികാः തന്ന തന്ന ഇതി അസ്മാഭിരുച്യത്തെ വൈയാകരണേന ഉച്യത്തെ. ബൗദ്ധാർത്ഥസ്യൈവ സർവത്ര ബോധവിഷയത്വേന ബാധസ്യ അഭാവാത് ബാധസ്യ അഭാവാത് അത്ര ശാബ്ദബോധേ ബാധഃ നാസ്തി. ശാബ്ദബോധേ ബാധാദേവ ശാബ്ദബോധോ ന ജായതേ ഇതി നൈയായികേന ഉക്തം. ശാബ്ദബോധേ ബാധഃ നാസ്തി. കുതഃ ശാബ്ദബോധः ബൗദ്ധം പദാർത്ഥമാശ്രിത്യ ജായതേ ന തു ബഹിർദേശേ വർത്തമാനം പദാർത്ഥം ആശ്രിത്യ ജായതേ. പൂർവമേവ ഉക്തം ഏഷ വന്ധ്യാസുതോ യാതി ഖപുഷ്പകൃതശേഖരः ഇത്യാദി അസ്മാഭിരുക്തം. തത്ര ച ഉക്തം ബൗദ്ധ ഏവ പദാർത്ഥः അസ്മാകം ന തു ബഹിഃ വർത്തമാനः പദാർത്ഥः ഇതി. തഥാ ച ബഹിഃ വർത്തമാനം അഗ്നിപദാർത്ഥം ആശ്രിത്യ സേകം കർത്തും ന ശക്യത്തെ. അതः അഗ്നിനാ സിഞ്ചതി ഇത്യതത് അയുക്തം. പരന്തു ബൗദ്ധൗ വർത്തമാനസ്യ അഗ്നി പദാർത്ഥസ്യ ഏതാദൃശ ബാധകത്വം നാസ്തി. ബാധകത്വം കുത്രൈവ ബഹിഃ വർത്തമാനസ്യ പദാർത്ഥസ്യൈവ ഇതരപദാർത്ഥം ബാധിതം സാമർഥ്യം. ബൗദ്ധൗ പദാർത്ഥസ്യ തു ബാധഃ നാസ്തി. പൂർവമേവ കിമുക്തം ബൗദ്ധപദാർത്ഥസ്യ വന്യേഃ ദാഹകത്വശക്തിः നാസ്തി ഇത്യുക്തം. തദ്വത് അत्रापि ഉച്യത്തെ ബാധഃ നാസ്തി ഇതി. അതः ബാധ അഭാവാത് തत्रापि കിം ജായത്തെ വാക്യാർത്ഥബോധः ജായത്തെ. കേവലം വാക്യാർത്ഥബോധः ജായത്തെ ന തു വന്യനഃ സിഞ്ചതി. ഹരിരപ്യാः അസത്യ തत्रापि ബൗദ്ധാർത്ഥസ്യ സർവത്ര ബോധാത് ഇതി. അത്യന്ത അസത്യഭിः അർത്ഥേ ജ്ഞാനം ശബ്ദ കരോതി ച ഇതി ഹരികാരിക. അത്യന്തം അസത്യഭി അർത്ഥേ അർത്ഥേ അത്യന്തം അസത്യഭി അർത്ഥേ അത്യന്തം അവിദ്യമാനേഭി ബാഹ്യേ പദാർത്ഥേ അത്യന്തം അവിദ്യമാനേ അഭി ശബ്ദഃ ജ്ഞാനം കരോതി. ശബ്ദഃ ജ്ഞാനം കരോതി. ശബ്ദഃ അർത്ഥം ജനയതി പദാർത്ഥം ബോധയതി. ബുദ്ധൗ പദാർത്ഥം ബോധയതി ഇതി. ബാഹ്യവസ്തുനഃ അത്യന്ത അഭാവേ സത്യഭി ബാഹ്യവസ്തുനഃ അത്യന്ത അഭാവേ സത്യഭി ശബ്ദഃ അർത്ഥം കരോതി. ശബ്ദേ ഉച്ചാരിതേ കസ്യചന അർത്ഥസ്യ പ്രതീതി അസ്മാകം ഭവതി. താദൃശം അർത്ഥമാശ്രിത്യ വാക്യാർത്ഥബോധः ജായത്തെ ഇതി. അതേവ അതോ വന്ധ്യാസുതാദിശബ്ദാനാം പ്രാതിപദികത്വം. അതः വന്ധ്യാസുതാദിശബ്ദാനാം പ്രാതിപദികത്വം പൂർവമേവ ഉക്തം. വന്ധ്യാः യാः സുതോ നാസ്തി അതः വന്ധ്യാസുതോ യാതി ഇത്യാദി വക്തും ന ശക്യത്തെ ഇത്യാദി ഉക്തം. തत्रापि വന്ധ്യാശബ്ദസ്യ അർത്ഥः ബുദ്ധൗ വർത്തते സുതശബ്ദസ്യാപി അർത്ഥः ബുദ്ധൗ വർത്തते. അതः വന്ധ്യാസുതः ഇത്യുക്തൗ ബാഹ്യാർത്ഥ അഭാവേപി അസ്മാകം കശ്ചന അർത്ഥः ജായത്തെ. ബുദ്ധൗ കശ്ചന അർത്ഥः ജായത്തെ. താദൃശം അർത്ഥമാശ്രിത്യ വന്ധ്യാസുതാദീനാം അർത്ഥവത്വം. അർത്ഥവത്വാത് പ്രാതിപദികത്വം. പ്രാതിപദികത്വാത് സ്വാദ്യുൽപത്തിഃ ഇത്യാദി ശക്തിപ്രകരണേ ഉക്തമേവ. അഥ യത്കിഞ്ചിത് അപരഃ കാര്യമുച്യത്തെ. യദി വന്യനാ സിഞ്ചതി ഇത്യത്ര കേവലം പദാർത്ഥബോധः ജായത്തെ തത്ര ശാബ്ദബോധः നാസ്തി തർഹി യ കശ്ചിത് ഉച്യത്തെ അയം വന്യനാ സിഞ്ചതി ഇത്യുച്യത്തെ. തത് ശ്രുത്വാ അപരഃ പൃച്ഛതി വന്യനാ ദ്രവദ്രവ്യഭാവം വന്യേः ദ്രവദ്രവ്യത്വം നാസ്തി. തേന കഥം സേകः ഉച്യത്തെ കഥം സിഞ്ചതി ഇതി ഉച്യത്തെ ഇതി. ഏകः വന്യനാ സിഞ്ചതി വന്യനാ സേകം കർത്തും ന ശക്യത്തെ തഥാപി ഉച്യത്തെ ഏകः വന്യനാ അഥവാ ഏകः അപരം പ്രതി ഉച്യത്തെ അയം വന്യനാ സിഞ്ചതി ഇത്യുച്യത്തെ. തദാനീം അപരഃ പൃച്ഛതി കഥം വന്യനാ സേകം ഉച്യത്തെ. സേകः ഉച്യത്തെ വന്യഃ നാമ ന ദ്രവദ്രവ്യം തേന സേകः കഥം ഉച്യത്തെ ഇതി പരിഹാസः ക്രിയത്തെ.
इति यदि परिहासः तत्र कर्तुं शक्यते तर्हि तत्र प्रथमं किम् आवश्यकं? शाब्दबोधः आवश्यकः। शाब्दबोधं विना, अर्थज्ञानं विना, वाक्यस्य बोधं विना परिहासः कर्तुं न शक्यते। एवम् अद्रवेण वह्निना कथं सेगं ब्रूषे इति हासः क्रियते, परिहासः क्रियते। यदि तत्र परिहासः क्रियते तर्हि प्रथमं तत्र वाक्यार्थबोधः जायते। अतः वह्निना सिञ्चति इत्यादौ न केवलं पदार्थबोधः अपि तु शाब्दबोधः जायते एव इति पुनरप्युच्यते। वह्निना सिञ्चति इत्यादौ बोध अभावे यदि बोधो न जायते तर्हि तद्वक्तारं प्रति वह्निना सिञ्चति इति वक्तारं प्रति अद्रवेण वह्निना कथं सेगं ब्रवीषि, अद्रवेण वह्निना कथं त्वं सेगं ब्रवीषि इति परिहासः कर्तुं न शक्यते इति। एवं चेत् वह्निना सिञ्चति इत्युक्ते शाब्दबोधः जायते। शाब्दबोधे जाते यः कश्चित् वह्निना सेगं कुर्यात्, यः कोऽपि घपुष्पैः शिरोलङ्कारं कुर्यात् इत्यादि प्रवृत्तिः स्याद्वा इति संशयः। यदि शाब्दबोधः जातः शाब्दबोधे सति तत्सदृशं कार्यं कर्तव्यं। तथा च वह्निना सिञ्चति इत्यस्य शाब्दबोधः यदि स्यात् तर्हि यः कोऽपि वह्निना सेगं कुर्यात् तद्वत् खपुष्पकृतशेखरादिकं च स्यात् इति चेत् न। केवलं शाब्दबोधः जायते, शाब्दबोधम् अनुसृत्य प्रवृत्तिस्तु न जायते। कुतः प्रवृत्तिः न जायते? वाक्यबोधे जाते बुद्धार्थविषये प्रवृत्तिस्तु न भवति। बुद्धार्थविषये प्रवृत्तिः न भवति। अग्निना सेगं न करोति, खपुष्पेण शिरोलङ्कारं न करोति। कुतः? बुद्धार्थे अप्रामाण्यग्रहात्। बुद्धार्थे तत्र प्रमाणं नास्ति। कुतः प्रमाणं नास्ति? इदं कीदृशं भवति? द्रवद्रव्यं न भवति। अतः तेन जलेनैव सेगं कर्तुं शक्यते, अद्रवेण सेगं कर्तुं न शक्यते इति उक्तस्य वाक्यस्य प्रामाण्यं नास्ति इति बोधः जायते। वाक्यार्थबोधे जातेपि कथम् एवं विधं सेगं कुर्याम्, अत्र प्रामाण्यं नास्ति इति अप्रामाण्यज्ञानात् किं न भवति? प्रवृत्तिः न भवति। तथा च केवलं पदार्थज्ञानमेव भवति इति नैयायिकाः। न केवलं पदार्थज्ञानं वाक्यार्थज्ञानमपि भवति, शाब्दबोधोऽपि भवति। कुतः इति चेत् बौद्धिक एव पदार्थः स्वीक्रियते। बौद्धस्य पदार्थत्वात् बहिः पदार्थत्व अभावेपि तत्र किं भवति? शाब्दबोधः जायते इत्यादि वन्ध्यासुतादिप्रकरणे अस्माभिः उक्तम्। एवं चेत् यदि शाब्दबोधः जायते तर्हि तादृशं शाब्दबोधमधिकृत्य प्रवृत्तिरपि जायेत इति चेत् प्रवृत्तिः न जायते। कुतः? अस्य शाब्दबोधस्य प्रामाण्य अभावात् इति। प्रामाण्य अभावात्, बुद्धार्थे प्रामाण्य अभावात् इति अन्यत्र विस्तरः लघुमञ्जूषायां प्रतिपादितम् इति। अन्यत्र इत्यनेन लघुमञ्जूषायाम् उक्तम्। तत्र प्रथमम् उक्तं बाधज्ञानं न कस्यापि ज्ञानस्य प्रतिबन्धकं भवति इति। बाधज्ञानं वह्निना सिञ्चति इत्यत्र बाधज्ञानं वर्तते। बाधज्ञानं कस्यापि ज्ञानस्य कस्यापि शाब्दबोधस्य प्रतिबन्धकं न भवति। बाधज्ञानं वर्तते इति हेतोः शाब्दबोधो न जायते इति वक्तुं न शक्यते। एवं च वह्निना सेचनस्य बाधः वर्तते, तथापि तत्र शाब्दबोधः जायते एव, ज्ञानस्य बाधः न भवति। तत्र कुतः? ज्ञानसामग्र्यां सत्यां
ജ്ഞാനം ജായതേ एव ज्ञानसामग्री ज्ञानसामग्री कः वह्निना इति करणे तृतीया वर्तते सिञ्चति इति सेकक्रियाबोधकः सिञ्चति इति पदमपि वर्तते तथा च ज्ञानसामग्री तत्र वर्तते ज्ञानसामग्र्यां सत्यां ज्ञानस्यैव सामग्री न तु सेदनस्य सामग्री अस्माकं बुद्धौ ज्ञानस्य सामग्री वर्तते वह्निना इति करणकारकं वर्तते सेकक्रियाबोधकं सिञ्चति इति पदं च वर्तते तथा च ज्ञानसामग्री तत्र वर्तते ज्ञानसामग्र्यां सत्यां बाधसत्त्वेपि ज्ञानं जायते अतः शब्दार्थ वाक्यार्थबोधः जायते तदनन्तरं यदि दुष्टसामग्री तर्हि तत्र प्रवृत्तिः न जायते सामग्री तत्र वर्तते दुष्टसामग्री तर्हि प्रवृत्तिः न जायते वह्निः सेचनं प्रति दुष्टसामग्री अतः यद्यपि वाक्यार्थबोधो जातः यद्यपि शाब्दबोधो जातः तथापि किं न भवति तत्र प्रवृत्तिः न भवति वह्निना सेकं कर्तुं न कोऽपि उत्साहते इत्यर्थः अन्यः योग्यता कुत्रचित् प्रतिपादितः तद् अत्र तु न उक्तं खडेन जलमाहर इत्युक्तौ सच्छिद्र इतरखडस्यैव जलाहरणे योग्यता इत्यादि कुत्रचित् उक्तं वर्तते जलेन खडेन जलमाहर इत्युच्यते तत्र कीदृशखडस्यैव जलाहरणे योग्यता सच्छिद्र इतर खडस्यैव छिद्राभावस्य द्वाराभावस्य खडस्यैव योग्यता इत्यादिकं कुत्रचित् उच्यते अत्र तु लघुमञ्जूष उक्तरीत्या लघुमञ्जूष उक्तरीत्या अत्र उक्तरीत्या च योग्यता शाब्दबोधं प्रति वस्तुतः न हेतुः इति पर्यवसनं कुतः पदार्थबोधः एव जायते इति नैयायिकेन उक्ते अस्माभिरुक्तं किमुक्तं शाब्दबोधः जायते एव लघुमञ्जूषायामपि उक्तं बाधः कस्यापि ज्ञानस्य बाधकं न भवति इति अतः ज्ञानं जायते एव बाधसत्त्वेपि ज्ञानं जायते योग्यता अभावेपि शाब्दबोधः जायते अतः आकाङ्क्षा यथा शाब्दबोधे सहकारिकारणं वस्तुतः भवति तद्वत् योग्यता सहकारिकारणं न भवति तस्य आवश्यकता नास्ति तदभावेपि वाक्यार्थबोधः जायते इति योग्यतायाः अभावेपि वाक्यार्थबोधः शाब्दबोधः जायते इति